ॐ अथ श्रीचण्डिकाध्यानम्। ॐ बन्धोकुकुसुमाभासां पञ्चमुण्डाधिवासिनीं स्फुरच्चन्द्रकलारत्नमुकुटां मुण्डमालिनीं त्रिनेत्रां रक्तवसनां पीनोन्नतघटस्तनीं पुस्तकं चाक्षमालां च वरं च भजकं क्रमात् दधतीं संस्मरेन्नित्यमुत्तरां नाजमानितां या चण्डी मधुकैटभादिदलिनी या माहिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डमथनी या रक्तबीजाशनी शक्तिशुम्भनिशुम्भदैत्यदलनी या सिद्धरात्रि परा सा देवी नवकोटिमूर्तिसहिता।